भगवद्गीता श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तावानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भोक्तासि मे सखा चेति रहस्यं हेतुदुत्तमम्। अर्जुन उवाच परं परमं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयम् त्वमाधौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्येहं वेद सर्वाणि न त्वं न त्ववेत्थ परन्तप। अजोऽपि संयव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामिधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवा संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवैयो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म वैति मामेति सोऽर्जुन। वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहुवो ज्ञानतपसा पूता मद्भवमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मां मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षतं कर्माणं सिद्धिं यजन्ता इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्णं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्याकर्तारम्ययम्। नामं कर्माणि लिम्पन्ति नामे कर्मफले स्पृह इति मां जानाति कर्मभिर्न स बाध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्वैव तस्मत्त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तते कर्म प्रवक्ष्यामि यज्ञत्वा मोक्षसे सुभत्। कर्मणो ह्यापि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् अकर्माणि च कर्म यः स बुद्धिमान् मनुष्येषु सायुक्तः कृत्स्न कर्मकृत्। यः सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानज्ञानज्ञानज्ञानकर्माणं तमाहुः पण्डितं बुधाः।
त्यक्त्वा कर्मफलं सङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत् चित्तात्मा त्यक्त्वा सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञ या या यज् यज्ञाचरतस्कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणो हुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनीं ध्रियानेन्ये संयमाग्निषु जुह्वति शब्दादीन विषयिनान्ये इन्द्रियाग्निषु जुह्वति सर्वानिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगज्ञौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्थपो यज्ञः योगयज्ञस्तथा परे स्वाध्याययज्ञयज्ञश्च यतयः संसिता व्रताः आपने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वे सर्वप्येते यज्ञविदः यज्ञक्षपितः कल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायल्लोकोऽस्ति यज्ञस्य कुतोऽन्यः कुरु सन्तमा एवं बहुविधा यज्ञः विधाता ब्रह्मणो मुखे कर्मजन् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयन् द्रव्यमायाद्याज्ञत् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानि नास्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् यस्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यास्यात्मन्यथो मयि अपि चेदस पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैदांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वमयै योगसंसिद्धः कालेनात्मनिविन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिं
अचिरेणाधिगच्छति अज्ञाश्च श्रद्धधानाश्च संशयात्मा विनश्यति नायल्लोकोऽस्तिन्न परः सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मावन्तन्न कर्माणि निबन्धन्ति धनञ्जय तस्मादज्ञानसम्भूतं वृत्तस्थं ज्ञानसीनात्मनः छित्त्वा संशययोगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां शास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चमोऽध्यायः। कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्मणं कृष्ण पुनर्योगं च संससि यच्छ्रेय एतयोरेकां तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासं कर्मयोगश्च निःश्रेयःसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगो वृद्धिक्बालाः प्रवदन्ति न पण्डिताः एकमाप्यस्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यः प्राप्यते स्थानं ततोऽध्यायैरपि गम्यते एकं सांख्यं च योगं च यः पश्येत् स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति योगयुक्तो निशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्वते तत्त्ववित् पश्यन् शृण्वन् स्पर्शन् जिघ्रन् अशृणन् गच्छन् स्वप्न् श्वसन् प्रलपन् निसृजन् गृहन् अन्निशन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्माण्येधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न सः पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि न कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यास्यस्ते सुखवशी नवद्वेदे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलं संयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतौ विभुः
अज्ञानेन वृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नासितामत अमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तथा स्तदात्मानः मानः तन्नष्टस्तत्परायणाः गच्छन्त्य पुनरावृत्तिम् ज्ञानविद्दु ज्ञान निर्धूतकल्मषाः विद्या विनय संपन्ने ब्रह्माणे गवि हस्तिनि शुनि चैव स्वपाके च पंडितः समदर्शिनः इहैव तैजन्तः सर्गः येषां साम्ये स्थितं मनः निर्दोषं हि सं ब्रह्म तस्मात् ब्रह्माणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिर्समामूढः ब्रह्मविब्रह्मणि स्थितः ब्रह्मस्पर्शस्वशक्तात्मा विन्द्यात्यात्मानि यत्सुखम् स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते एहि संस्पर्शजा भोग आह दुःखयूनाय एव ते आद्यन्तवन्तः कौन्तेय नातेषु रमते बुधः शक्नोति हैव यः सोढुं प्रक्षरीर विमोक्षणत् कामक्रोधोद्भवन् वेगं सायुक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तदान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनै यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शं कृत्वा बहिर्बाह्यं चक्ष्णुश्चैवान्तरे भ्रुवोः प्राणापानौ समो कृत्वा नासाभ्यन्तरचारिणौ यत्तेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणाः परायणः विगतेच्छाभयक्रोधः यः सदा युक्त एव सः भोक्तारयज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः योगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमितः प्राहुः योगं तव विद्धि पाण्डव न ह्यसन्न्यास्तसङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्म योगारूढस्य तस्थैव
कारणमुच्यते। यदा हि नेन्द्रियार्थेषु न न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मानं नात्मानमव साधयेत्। आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मा तात्मनैव वर्तते तात्माव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तदा मानपमानयोः ज्ञानविज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः। सृहन्मित्रार्युदासीन मध्यस्थ देश्य बन्धुषु साधुष्वापि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मानं स्थितः। एकाकीयत चित्तात्मा निराशीरपरिग्रह। शुचौ देशे प्रतिष्ठाप्य स्थित स्थिरमास नमात्मानः। नात्युत्सृतं नातिनीचं शैलाजिनकुशोत्तरम्। तत्रिकेघ्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्य युञ्जात् योगमात्मविशुद्धये। समं कया शिरोग्रीवं धारयन्नचलं स्थिरं सप्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्म विगतभिः ब्रह्मचारिव्रते स्थितः। मनः संयम्य मच्चित्तः युक्त आसीत मत्परः। युञ्जन्नेवं सदात्मानं योगी नियतमानसः। शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। नतुस्तु योगोऽस्ति न चैकान्तमनश्नतः। न चातिस्वप्नशीलस्य जाग्रतो नैन चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनयतञ्चित्तम् आत्मन्यैवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युक्ते तदा। यथा दीपो निवतास्तः नेङ्गते सोपमा स्मृता। योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। यत्रो परमते चित्तं निरुद्धै योगसेवया। यत्र चैवात्मनात्मानं पश्यन्नात्मानि तुष्यति। सुखमात्यन्तिकैयतत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः। यल्लब्ध्वा चापरल्लाभं
मन्यतेनाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचलायते तद्विद्या दुःखसंयोग तद्विद्या दुःखसंयोगवियोगै योगसंज्ञितम् स निश्चयेन योक्तव्य योगो निर्विण्ण चेतसा संकल्प प्रभावान् कामान् त्यक्त्वा सर्वनशेषतः मनसैवेन्द्रियग्रामं विनयम्य समन्ततः शनैश्शनैश्चु परमेत बुद्ध्या धृतिगृही गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नय नय नययेत्तत् आत् ततस्ततो नियम्यैतत् आत्मन्येवावशन्नयत् प्रशान्त मनस् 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 मनसं मनसं ह्येन्यं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूता ब्रह्मभूतमकल्मषम् युञ्जीनेवं सदात्मानं योगी कल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तम् अत्यन्तं सुखमाप्नोते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि इक्षते योगयुक्तात्मा सर्वत्र समदर्शिनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि सचेमे न प्रणश्यति सर्वभूतस्थितौ यो मां भजत्येकत्वभाषितः योगस् योगस्थया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्याहं विग्रहं मन्ये वायुरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यन्ते असह्यात्माना योगः दुष्प्राप इति मे मतिः व्यस्यात्मान तु यथाता शक्न्यो वाप्तुमापायतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाञ्चलितमानसः अप्राप्य योगसंसिद्धिं गङ्गाति कृष्ण गच्छति कच्चिन्नो भयविभ्रष्ट छिन्नाभ्रविनश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वद्धन्यः संशयस्यास्य चेता न ह्युपपाद्यते उवाच पात नैवेह नामुत्र
विनाशस्तस्य विद्यते न हि कृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतल्लोकन् उषित्व शाश्वतः समाः सूचिनं श्रीमतं गेहे भ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतादिदुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते चाततो भूयः संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यानशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मति वर्तते प्रयत्नाध्यातमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति परं गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्म्यभ्यश्चाधिको योगी तस्मद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्तः समे युक्तात्तमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु।